अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्ना विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस् तस्मै श्रीगुरवे नमः। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयं य एव सर्वसम्प्राप्तिः तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत् सर्वं तस्मै श्रीगुरवे नमः। ज्ञानशक्ति समारूढ तत्त्वमाला विभूषितः भुक्तिमुक्ति प्रदाताय तस्मै श्रीगुरवे नमः। अनेक जन्म सम्प्राप्त सर्वकर्मविदाहिने स्वात्मज्ञान प्रभावेण तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथो मद्गुरुस्त्रीजगद्गुरुः महात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदम् मन्त्रमूलं गुरोर्वाक्यम् मोक्षमूलं गुरोः कृपा। गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरुः परतरं नास्ति तस्मै श्रीगुरवे नमः। सप्तसागरपर्यन्त तीर्थस्नानादिकं फलम् गुरोरङ्घ्रीपयो बिन्दु सहस्रांशेन दुर्लभम्। हरौ रुष्टे गुरुस्त्राता गुरोः रुष्टे न कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजेत्। गुरुरेव जगत् सर्वं ब्रह्म विष्णु शिवात्मकम् गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुम्। ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयोऽसौ गुरुमार्गिभिः। यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेद् गुरुम्। गुरोः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवाः समर्थाः प्रभवादौ च कैवल्यं गुरुसेवया। गुकारस्त्वन्धकारश्च ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। गुकारः प्रथमो वर्णो मायादिगुणभासकः
रुकारो द्वितीयो ब्रह्म माया भ्रांति विनाशकम् मंत्रराजमिदं देवी गुरुरित्यक्षरद्वयम् स्मृति वेदार्थवाक्येन गुरुः साक्षात् परम पदम् श्रीमत् परब्रह्म गुरुं स्मरामि श्रीमत् परब्रह्म गुरुं वदामि श्रीमत् परब्रह्म गुरुं नमामि श्रीमत् परब्रह्म गुरुं भजामि संसार वृक्षमारूढाः पतन्तो नरकार्णवे येन चैवोद्धृताः सर्वे तस्मै श्री गुरवे नमः ब्रह्मानन्दम् परमसुखदम् केवलम् ज्ञानमूर्तिम् द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम् एकम् नित्यम् विमलम् अचलम् सर्वधि साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुम् तं नमामि गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरे